भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्र मरुदर्क किरीट कोटि सङ्घट्टिताङ्घ्रि कमलामल कान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रह ग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरार्थितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार कूपमति घोरमगाधमूलम् सम्प्राप्य दुःखशत सर्प समाकुलस्य दीनस्य देव कृपया शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पीड्यमान वपुषः सकलार्थितस्य प्राण प्रयाण भव भीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प विषदष्ट भयोग्र तीव्रदंष्ट्राकराल विषदग्ध विनष्ट मूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार जालपतितस्य जगन्निवास सर्वेन्द्रियार्थ बडिशाग्रझषोपमस्य प्रोत्कम्पित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघ बीजमनन्त कर्म शाखायुतं कर्णपत्रमनङ्ग पुष्पम् आरुह्य दुःख।